आत्मनश्च परस्यापि यः करोति अन्तरोदरम् तस्य भिन्नदृशो मृत्युः विदधे भयमुल्बणम् अधमां सर्वभूतेषु भूतात्मानं कृतालयम् अर्हये धानमानाभ्याम् मैत्र्या भिन्नेन चक्षुषा जीवा श्रेष्ठा हि अजीवानाम् ततः प्राणभृतः शुभे ततः सचित्ता प्रवराः ततश्च इन्द्रियवृत्तयः तत्रापि स्पर्शवेदिभ्यः प्रवरारसवेदिनः तेभ्यो गन्धविदः श्रेष्ठाः ततः शब्दविदो वराः रूपभेदविदस्तत्र ततश्चोभयतो दतः तेषां बहुपदा श्रेष्ठाः चतुष्पादस्ततो द्विपात् ततो वर्णाश्च चत्वारः तेषां ब्राह्मण उत्तमः ब्राह्मणेषु अपि वेदज्ञः अर्थ
अर्थज्ञोऽभ्यधिकस्ततः ब्राह्मणेषु अपि वेदज्ञः अर्थज्ञोऽभ्यधिकस्ततः अर्थज्ञात् संशयच्छेदा ततः श्रेयान् स्वकर्मकृत् मुक्तसङ्गस्ततो भूयान् अदोग्धा धर्ममात्मनः तस्मान्मय्यर्पिता शेष क्रियार्थात्मा निरन्तरः मयि अर्पितात्मनः पुंसः मयि सन्न्यस्तकर्मणः न पश्यामि परं भूतम् अकर्तुः समदर्शनात् मनसैतानि भूतानि प्रणवेद् बहुमानयन् ईश्वरो जीवकलया प्रविष्टो भगवानिति भक्तियोगश्च योगश्च मया मानव्युदीरितः त्रयोरेकतरेणैव पुरुषः पुरुषं व्रजेत् एतद्भगवतो रूपम् ब्रह्मणः परमात्मनः परं प्रधानमव्यक्तम्
प्रधानं पुरुषम् दैवं कर्म विचेष्टितम् रूपभेदास्पदं दिव्यम् काल इत्यभिधीयते भूतानामहदादीनाम् यतो भिन्नदृशां भयम् योऽन्तः प्रविश्य भूतानि भूतैरत्यखिलाश्रयः तविश्वाख्योऽधियज्ञोऽसौ कालः कलयतां प्रभुः चास्य कच्चिद्दयितः न द्वेष्यो न च बान्धवः आविशत्य प्रमत्तोऽसौ प्रमत्तं जनमन्तकृत् यद्भयाद्वाति वातोऽयम् सूर्यस्तपति यद्भयात् यद्भयाद् वर्षते देवः भगनो भाति यद्भयात् यद्वनस्पतयो भीता लताश्च औषधिभिः सह ते स्वे कालेऽभिगृह्णन्ति पुष्पाणि च फलानि च स्रवन्ति सरितो भीता नोत्सर्पत्युदधे यतः
अग्निरिन्धे सगिरिभिः पूर्णमज्जति यद्भयात् नभो ददाति श्वसताम् पदं यन्नियमाददः लोकं स्वदेहं तनुते महान् सप्तभिरावृतम् गुणाभिमानिनो देवाः सर्गादिश्वस्य यद्भयात् वर्तन्ते नु युगं येषाम् वश एतच्चराचरम् ओऽनन्तोऽन्तकरकालः अनादिरादिकृतव्ययः जनं जनेन जनयन् कारयन् मृत्युनान्तकम् जनं जनेन जनयन् मारयन् मृत्युनान्तकम्